श्रीकालीकवचम् भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा, तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया, यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं, न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी, विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी, कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी, उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा, धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतु, मिता पान्तु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा, ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी च कटी पातु तथैव जानुयुग्मकम्, अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः, रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे, ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान्, दक्षिणा कालिका देवी व्यपकत्वे सदावतु। इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां, न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति, तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा, तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया, यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं, न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी, विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी, कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी, उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा, धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतु,
मितापान्तोस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मितापान्तोस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या
कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पान्तुस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पान्तुस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु
नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मितापान्तोस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु
कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मितापान्तोस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मितापान्तोस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं
कौमारी च कटिपातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पान्तुस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं।
श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पान्तुस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा धनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पान्तुस्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटी पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे
वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंहे पत्रस्था देवतावतुः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दिक्षु पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकश्च जलाधिकान् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् श्रीकालीकुलसर्वस्वी कालीकवचं श्रीकालिकादेव्यार्पणमस्तु।